स्तुतिशतकं पाण्डित्यं परमेश्वरी स्तुतिविधौ नैवाश्रयन्ते गिरा वैरिञ्चान्यपि गुम्फनानि विगलद् गर्वाणि शर्वाणि ते स्तोतुं त्वां परिपुल्लनीलनलिन श्यामाक्षि कामाक्षि मां वाचालीकुरुते तथापि नितरां त्वत्पादसेवादरः तापिञ्चस्तबकत्विषे तनुभृतां दारिद्र्यमुद्राद्विषे संसाराख्यतमो मुषे पुररिपोः वामाङ्कसीमाजुषे कम्पातीरमुपेयुषे कवयतां जिह्वाकुटीं जग्मुषे विश्वत्राणपुषे नमोऽस्तु सततं तस्मै परं ज्योतिषे यं सन्ध्यारुणयन्ति शङ्करजटा कान्तारचन्द्रार्भकं सिन्दूरयन्ति च ये पुरन्दरवधू सीमन्तसीमान्तरे पुण्यं ये परिपक्वयन्ति भजतां काञ्चीपुरे माम् अमी पायासु परमेश्वरप्रणयिनी पादोद्भवा पांसवः कामाडम्बरपूरया शशिरुचा कम्रस्मितानां त्विषा कामारेरनुरागसिन्धुमधिकं कल्लोलितं तन्वती कामाक्षीति समस्तसज्जननुता कल्याणदात्री नृणां कारुण्याकुलमानसा भगवती कम्पातटे जृम्भते काम अक्षीणपराक्रमप्रकटनं सम्भावयन्ती दृशा श्यामाक्षीरसहोदरस्मितरुचि प्रक्षालित आशान्तरा वामाक्षी जनमौलिभूषणमणिः वाचां परा देवता कामाक्षीति विभाति कापि करुणा कम्पातटिन्यास्तटे श्यामा काचन चन्द्रिका त्रिभुवने पुण्यात्मनात् आनने सीमाशून्यकवित्ववर्षजननी या कापि कादम्बिनी मारारातिमनोविमोहनविधौ काचित्तमक्कन्दली कामाक्ष्या करुणाकटाचलहरी कामाय मे कल्पताम् प्रौढध्वान्तकदम्बके कुमुदिनी पुण्याङ्कुरं दर्शयन् ज्योत्स्नासङ्गमनेऽपि कोकमिथुनं मिश्रं समुद्भावयन् काळिन्दीलहरी दशां प्रकटयन् कम्रां नवसी अद्भुतां काश्चित् नेत्रमहो महोत्सवो विजयते काञ्चीपुरे शूलिनः तन्द्राहीनतमाल नीलशुषमैः तारुण्यलीलागृहैः तारानाथकिशोरलाञ्छितकचैः ताम्रारविन्देक्षणैः मातः संश्रयतां मनो मनसि च प्रागल्भ्यनाडिन्दमैः कम्पातीरचरैः घनस्थनभरैः पुण्याङ्कुरैः शाङ्करैः नित्यं निश्चलतामुपेत्यमरुतां रक्षाविधिं पुष्णति तेजःसञ्चयपाटवेन किरणान् उष्णद्युते मुष्णति काञ्चीदेशगतापि दीप्तजननी विश्वान्तरे जृम्भते काचिच्चित्रमहो स्मृतापि तपसां निर्वापिका दीपिका कान्तैः केशरुचां चयैः भ्रमरितं मन्दस्मितैर्पुष्पितं कान्त्या पल्लवितं तदैव पदयोः नेत्रत्विषा पत्रितं कम्पातीरवनान्तरं विदधति कल्याणजन्मस्थली काञ्चीमध्यमहामणिर्विजयते काचित् कृपा कन्दली राकाचन्द्रसमानकान्तिवदना नाकादिराजस्तुता मूकानामपि कुर्वती सुरदिनी नीकाशवाग्वैभवं श्रीकाञ्चीनगरी विहाररसिका शोकापहन्त्री सताम् एका पुण्यपरा पशुपतेः आकारिणी राजते जाता शीतलशैलतः सुकृतिनां दृश्या परं देहिनां लोकानां क्षणमात्रसंस्मरणतः सन्तापविच्छेदिनी आश्चर्यं बहुकेलनं वितनुते नैश्चल्यमा बिभ्रति
कम्पायास्तटसीं निकापि तटिने कारुण्यपातो मयि ऐक्यं येन विरच्यते हरतनौ दम्बावपुम्बावयोः रेखा यत्कचसीं निशेखरदशां नैशाकरी गाहते औन्नत्यं परमेति येन स महान् मेनासकः सानुमान् कम्पातीरविहारिणा स शरणाः तेनैव दाम्ना वयम् अश्नोश्च स्तनयो श्रिया श्रवणयोः बाह्वोश्च मूलं स्पृशन् उत्तंसेन मुखेन च प्रतिदिनं द्रुह्यन् प्रयोजन्मने माधुर्येण गिरां गतेन मृदुना हंसाङ्गनां ह्वपयन् काञ्चीसीं निचकास्ति कोऽपि कविता सन्तानबीजाङ्कुरः खण्डं चान्द्रमसंवतं समनिशं काञ्चीपुरे केलनं कालायश्चवि तस्करीं तनुरुचिं कर्णे जपे लोचने तारुण्य ऊष्म नखम्पचस्तनवरं जङ्गास्पृशं कुन्तलं भाग्यं देशिकसञ्चितं मम कदा सम्पादयेत् अम्बिके तन्वानं निजकेलिसौदसरणिं नैसर्गिकीणां गिरं केदारं कविमल्लसूक्तिलहरी सस्यश्रियां शाश्वतम् अंहो वञ्चन चुञ्चु किञ्चन भजे काञ्चीपुरे मण्डनं पर्यायच्छवि पाकशासनमणेः पौष्पेशवं पौरुषम् आलोके मुखपङ्कजे च ददति सौदाकरीं चातुरीं चूडालङ्क्रियमाणपङ्कजवनी वैरागमप्रक्रिया मुग्धस्मेरमुखी घनस्तनतटी मूर्च्छालमध्याज्जिता काञ्चीसीमनि कामिनी विजयते काचिज्जगन्मोहिनी यस्मिन् अम्ब भवत्कटाक्षरजनी मन्देऽपि मन्दस्मिता ज्योत्स्ना संस्नपिता भवति अभिमुखी तं प्रति अहो देहिनं द्राक्षा माक्षिकमाधुरी मदबर व्रीडाकरी वैकरी कामाक्षी स्वयमातनोति अभिसृतिं वामेक्षणा इव क्षणं कालिन्दी जलकान्तयस्मितरुचिः स्वर्वाहिनी पातसी प्रौढध्वान्तरुचस्फुट अधरं महो लौहित्यसन्ध्योदये माणिक्य उपलकुण्डल अंशुशिखिनी व्यामिश्रधूमश्रियः कल्याण एकभुवकटाक्षशुषमाः कामाक्षिराजन्ति ते जयति निनदत्काञ्चि काञ्चिविभूषणमालिका कचबरलसच्चन्द्रा चन्द्रावतंस सधर्मिणी कविकुलगिरः श्रावं मिलत्पुलकाङ्कुरा विरचितशिरः कम्पातटे परिशोभते सरसवचसां वीची नीची भवन्मधुमाधुरी भरितभुवना कीर्ति मूर्तिर्मनोभवजित्वरी जननी मनसः योग्यं भोग्यं नृणां तव जायते कथमिव विना काञ्चीभूषे कटाक्षतरङ्गितं भ्रमरितसरित्कूले नीलोत्पलप्रभया आभया नतजनतमखण्डी तुण्डीरसीम्नि विजृम्भते अचलतपसां एकः पाकः प्रसूनशरासन प्रतिबडमनोहारि नारीकुल एकशिखामणि मधुरवचसः मन्दस्मेरा मतङ्गजगामिनः तरुणिमजुषः तापिञ्च आभाः तमपरिपन्थिनः कुचभरनताः कुर्युः भद्रं कुरङ्गविलोचनाः कलितकरुणा काञ्चीबाजः कपालिमहोत्सवाः कमलसुषमा कक्ष्यारोगे विचक्षणवीक्षणाः कुमुदसुकृत्क्रीडा चूडालकुन्तलबन्धुराः रुचिरुचिभिः तापिञ्जश्रीप्रपञ्चनचुञ्चुवः पुरविजयिनः कम्पातीरे स्फुरन्ति मनोरथाः
कलितरतयः काञ्ची लीलाविदौ कविमण्डली वचनलहरी वासन्तीनां वसन्तविभूतयः कुशलविदये भूयासुः मे कुरङ्गविलोचनाः कुसुमविशिख अरातेः अक्ष्णां कुतूहलविभ्रमाः कबलिततमस्काण्डाः तुण्डीरमण्डलमण्डनाः सरसिजवनी सन्तानानाम् अरुन्तुदशेखराः नयनसरणेः नेदीयांसः कदानुभवन्ति मे तरुणजलदश्यामा शम्भोः तप फलविभ्रमाः अचरमं यिषुं दीनं मीनध्वजस्य मुखश्रिया सरसिजभुवः यानं म्लानं गतेन च मञ्जुना त्रिदशसदसाम् अन्नं खिन्नं गिरा च वितन्वती तिलकयति सा कम्पातीरं त्रिलोचनसुन्दरी जननी भुवने चक्रं ये अहं कियन्तम् अनेकसम् कुपुरुषकरभ्रष्टैः दुष्टैः धनैरुदरम्बरिः तरुणकरुणे तन्द्राशून्ये तरङ्गयलोचने नमति मयि ते किञ्चित् काञ्चीपुरी मणिदीपिके मुनिजनमनपेटी रत्नं सुरत्करुणानटी विहरणकलागेहं काञ्चीपुरी मणिभूषणं जगति महतः मोहव्यादेः नृणां परम औषधं पुरहरदृशां साफल्यं मे पुरः परिजृम्भतां मुनिजनमनोधाम्ने धाम्ने वचोमय जाह्नवी हिमगिरितटप्राग्भाराय अक्षराय परात्मने विहरणजुषे काञ्चीदेशे महेश्वरलोचन त्रितयसरसक्रीडा सौदाङ्गणाय नमो नमः मरकतरुचां प्रत्यादेशं महेश्वरचक्षुषाम् अमृतलहरीपूरं पारं भवाख्यपयोनिदेहे सुचरितफलं काञ्चीबाजः जनस्य पचेलिमं हिमशिखरिणः वंशस्य एकं वतंसम् उपास्महे प्रणमनदिनारम्भे कम्पानदी सखीतावके सरसकविता उन्मेषपूषा सतां समुदञ्चितः प्रतिबडमहाप्रौढ उद्यत्कवित्वकुमुद्वतीं नयति तरसा निद्रामुद्रां नगेश्वर कन्यके शमितजडिमारम्भा कम्पातटी निकटेच्छरी निगतदुरितस्तोमा सोमार्धमुद्रितकुन्तला पुलितसुमनो वाञ्छा पाञ्चायुधी परदेवता सफलयतु मे नेत्रे गोत्रेश्वर प्रियनन्दिनी मम तु दिशना पीड्या जाड्यातिरेककथं त्वया कुमुदसुषमा मैत्री पात्री वतंसितकुन्तला जगति शमितस्तम्भां कम्पानदी निलयाम् असौ शयति हि कलत्तन्द्रा चन्द्रावतंस सधर्मिणी परिमलपरिपाक उद्रेकं पयोमुचिकाञ्चने शिखरिणि पुनद्वैदीभावं शशिनी अरुण आतपम् अपि च जनयन् कम्बोः लक्ष्मीम् अनम्बुनि कोऽपि असौ कुसुमधनुषः काञ्चीदेशे चकास्ति पराक्रमः पुरदमयितुः वाम उत्सङ्गस्थलेन रसज्ञया सरसकविता बाजां काञ्चीपुर उदरसीमया तटपरिसरैः नीहार अद्रेः वचोभिरकृत्रिमैः किमिव न तुलाम् अस्मत् चेतक महेश्वरी गाहते नयनयुगळीमस्माकीनां कदानुफले ग्रही विदधति गतो व्याकुर्वाणा गजेन्द्रचमत्क्रिया मरकतरुचो देहे ईशाना गणस्थर नमृताः सुकृतविभवा प्राञ्चक काञ्चीवतंस दुरन्दराः मनसि जयशः पारम्पर्यं मरन्दजरीसुवां कविकुलगिरां कन्दं कम्पानदीतटमण्डनं
मधुरललितं मत्कं चक्षुः मनीषिमनोहरं पुरविजयिनः सर्वस्वं तत्पुरस्कुरुते कदा शिथिलिततमो लीलां नील अरविन्दविलोचनां दहनविलसत्फालां लीलागताश्रितकाञ्चिकां करदलसच्छूलां काल चित्तहरां परां मनसिज धनुशालां येला अलकां समुपास्महे कलालीलाशाला कविकुलवच कैरववनी शरज्योत्स्नाधारा शशधर शिशु श्लाघ्यमुकुटी पुनीते नखकम्पा पुलिनतट सौहार्दतरला कदा चक्षुर्मार्गं कनकगिरिदानुष्कं महिषी नमस्तात् नम्रेभ्यः स्तनकलशभारेण गुरुणा ददानेभ्यः चूडाभरणम् अमृतस्यन्ति शिशिरं सदा वास्तव्येभ्यः सविद भुवि कम्पाख्य सरितः यशो व्यापारेभ्यः सुकृतविभवेभ्यः रतिपतेः असूयन्ति काचित् मरकतरुचो नाक्यमुकुटी कदम्बं चुम्बन्ति चरणनखचन्द्रांशुपटलैः तमो मुद्रां विद्रावयतु मम काञ्चीनिलयना हर उत्सङ्ग श्रीमन्मणिगृह महादीपकलिका अनाद्यन्ता काची सुजननयन आनन्दजननी निरुन्दाना कान्तिं निजरुचिविलासैर्जलमुछां स्मरारे तारल्यं मनसि जनयन्ति स्वयमहो गलत्कम्पा शम्पा परिलसति कम्पा परिसरे सुधाडिण्डीरश्रीं स्मितरुचिषु तुण्डीरविषयं परिष्कुर्वाणासौ परिहसितनीलोत्पलरुचिः स्तनाभ्यामानम्रा स्तभगयतु मे काङ्क्षिततरुं दिशाम् ऐशानीनां सुकृतफलपाण्डित्यगरिमा कृपाधारा द्रोणी कृपणदिशनानां प्रणमतां निगन्त्रीं सन्तापं निगममुकुट उत्तंसकलिका पराकाञ्ची लीला परिचयवती पर्वतसुता गिरां नीवी देवी गिरिशपरतन्त्रा विजयते कवित्वश्रीकन्दः सुकृतपरिपाटी हिमगिरेः विधात्री विश्वेशां विषमशरवीरध्वजपटी सखी कम्बानद्याः पदहसितपातोजयुगली पुराणी पायात्नक पुरमतनसाम्राज्यपदवी दरिद्राणां मध्ये दरदलिततापिञ्जसुषमाः स्तनाभोगक्लान्ताः तरुणहरिण करुणाङ्क अङ्कितकचाः हराधीना नानाविबुधमुकुटीचुम्बितपदाः कदा कम्पातीरे कथय विकरामो गिरिसुते वरीवर्तुं स्थेमा त्वयि मम गिरां देवि मनसः नरीनर्तुं प्रौढा वदनकमले वाक्यलहरी चरीचर्तुं प्रज्ञाजननी जडिमानपरजने सरीसर्तुं स्वैरं जननिमयि कामाक्षि करुणा क्षणाते कामाक्षि भ्रमरसुषमा शिक्षणगुरुः कटाक्षव्याक्षेपक मम भवतु मोक्षाय विपदा नरीनर्तुं स्वैरं वचनलहरी निर्जरपुरी सरिद्दीची नीची करणपुटुपटुः हास्ये मम सदा पुरस्तात् मे भूयः प्रशमनपरः स्ताद्भवरुचां प्रचारस्ते कम्पा तटविहृति सम्पादिनी ऋषोः इमां याञ्चाम् उरीकुरु जननि दूरीकुरु तमः परीपाकं मत्कं सपदि बुधलोकं च नय माम् उदञ्चन्ति काञ्चीनगरनिलये त्वत्करुणया समृद्धा वाग्दाडी परिहसितमाध्वीकवयताम् उपादत्ते मारप्रतिभटजडाचूटमुकुटी कुटीर उल्लासिन्याः शतमकतटिन्या
पठीं श्रियं विद्यां बुद्धिं जगति नमतां त्वामतयशः सुपुत्रान् प्रादत्ते तव झटिति कामाक्षि करुणां त्रिलोक्यामादिक्यं त्रिपुरपरिपन्थिप्रणयिनी प्रणामस्त्वत्पादे शमितदुरिते किं न कुरुते मनस्तम्भं स्तम्भं गमयतु उपकम्पं प्रणमतां सदा लोलं नीलं चिकुरजितलोलम्बनिकरं गिरान्दोरं स्मेरं धृतशशिकिशोरं पशुपतेः दृशाम्भोग्यं योग्यं तुयिनगिरिभाग्यं विजयते घनश्यामान् कामान्तकं महिषी कामाक्षि मधुरान् दृशां पातान् एतान् अमृतजलशीतान् अनुपमान् भववुत्पाते भीते मयि वितरनाते दृढभवन् मनःशोके मोके हिमगिरिपताके करुणया नथानां मन्दानां भवनिगळबन्धाकुलधियां महान्द्यं वृन्दानाम् अभिलषितसन्तानलतिकां चरन्तीं कम्पायाः तटभुवि सवित्रीं त्रिजगतां स्मरामस्तां नित्यं स्मरमतनजीवातु कलिकां पराविद्या हृद्याश्रितमदनविद्यामरकत प्रभानीला परवशितशूलायुधमनाः तमपूरं दूरं चरणनतपौरन्दरपुरी मृगाक्षी कामाक्षी कमलतरलाक्षी नयतु मे अहन्ताख्यामत्खं कबलयति हाहन्तहरिणी हठात् संविद्रूपं हरमहिषी संशयाङ्कुरमसौ कटाक्षव्याक्षेप प्रकटहरिपाषाणपटलैः इवामुच्चैः उच्चाटय जडिति कामाक्षि कृपया बुधे वा मूके वा तव पतति यस्मिन् क्षणमसौ कटाक्षकामाक्षि प्रकटजडिमक्षोधपटिमां कथं कारं न अस्मै करमुकुलचूडालमुकुटाः नमो वाकं ब्रूयुः नमचि परिपन्ति प्रभृतयः प्रतीचीं पश्यामः प्रकटरुचिनिवारकमनिष प्रवासद्रीचीनां प्रदलित षडाधारकमलां चरन्तीं सौषुम्ने परपद इन्दुप्रविगलत् सुधार्द्रां कामाक्षीं परिणतपरञ्ज्योतिरुदयाम् जम्बारातिप्रभृतिमुकुटीः पादयो पीठयन्ती कुम्भान् वाचां कविजनकृतान् स्वैरमारामयन्ती शम्पालक्ष्मीं मणिगणरुचा पाटलै प्रापयन्ती कम्पातीरे कविपरिषदां जृम्भते भाग्यसीमां चन्द्रापीडां चतुरवदनां चञ्चल अपाङ्गलीलां कुन्दस्मेरां कुचभरनतां कुन्तल उद्धूतभृङ्गां मारारातेः मदनशिखिनं मांसलं दीपयन्तीं कामाक्षीं तां कविकुलगिरां कल्पवल्लीम् उपासे कालाम्बोधप्रकरसुषमां कान्तिभिः तर्जयन्ती कल्याणानामुदयसरणिः कल्पवल्ली कवीनां कन्दर्पारेः प्रियसखचरी कल्मषाणां निहन्त्री काञ्चीदेशं तिलकयति सा कापि कारुण्यसीमाम् ऊरीकुर्वन्नुरसिजतटे चातुरीभूधराणां पातोजानां नयनयुगले पारिपन्त्यं वितृण्वन् कम्पातीरे विहरति रुचा मोगयन्मेघशैलीं कोकद्वेषं शिरसि कलयन् कोऽपि विद्याविशेषः काञ्चीलीला परिचयवती कापि तापिञ्चलक्ष्मीः जाड्यारण्ये हुतवहशिखा जन्मभूमिकृपायाः माकन्दश्रीः मधुरकविता चातुरी कोकिलानां मार्गे भूयान् मम नयनयोः मान्मती कापि विद्या सेतुर्मातः मरकतमयो भक्तिभाजाम्बवाब्धौ
लीलालोला कुवलयमयी मन्मान्मती वैजयन्ती काञ्चीभूषा पशुपतिदृशां कापि काल अञ्जन आळी मत्खं दुःखं शिथिलयतु ते मञ्जुळा अपाङ्गमाला व्यावृण्वानाः कुवलयदलप्रक्रिया वैरमुद्रा व्याकुर्वाणा मनसि च माहारज साम्राज्यलक्ष्मीं काञ्चीलीला विकृतिरसिके काङ्क्षितं न क्रियासुः बन्धच्छेदे तव नियमिनां बद्धदीक्षा कटाक्षाः कालाम्बोधे शशिरुचिदलं कैतकं दर्शयन्ते मध्ये सौदामिनी मधुलिकां मालिकां राजयन्ते हंस अरावं विकच विकमले मञ्जुम् उल्लासयन्ति कम्पातीरे विलसति नवा कापि कारुण्यलक्ष्मीः चित्रं चित्रं निजमृदुतया भर्सयन् पल्लवाळी पुंसां कामान् भुवि च नियतं पूरयन् पुण्यभाजां जातशैलात् न तु जलनिदेहे स्वैरसञ्चारशीलः काञ्चीभूषा कलयतु शिवं कोऽपि चिन्तामणिर्मे ताम्राम्बोजं जलदनिकटे तत्र बन्दूकपुष्पं तस्मिन् मल्लीकुसुमसुषमां तत्र वीणानिनादं व्यावृण्वाना सुकृतलहरी कापि काञ्चीनगर्याम् ऐशानी सा कलयति तराम् ऐन्द्रजालं विलासम् आहारांशं 13 सदसाम् आश्रये चातकानाम् आकाश उपरि अपि च कलयन् आलयं तुङ्गमेषां कम्पातीरे विहरति तरां कामधेनुः कवीनां मन्दस्मेरः मदननिगम प्रक्रिया सम्प्रदायः आर्द्रीभूतैः अविरलकृपैः आत्तलीलाविलासैः आस्थापूर्णैः अधिकचपलैः अञ्चित अम्बोजशिल्पैः कान्तैर्लक्ष्मी ललितभवनैः कान्तिकैवल्यसारैः काश्मल्यं नः कबलयतु सा कामकोटिकटाक्षैः आधून्वन्ते तरलनयनैः आङ्गजीं वैजयन्ते आनन्दिन्यै निजपदजुषाम् आत्तकाञ्चीपुरायै अस्माकीनं हृदयमखिलैः आगमानां प्रपञ्चैः आराध्यायै स्पृहयति तराम् आदिमायै जनन्यै दूरं वाचान् 13 सदसां दुःखसिन्धोतरित्रं मोहक्षेलक्षितिरुहवनि क्रूरधारा असिपत्रं कम्पातीरप्रणयिकविभिः वर्णिता उद्यच्चरित्रं शान्त्यै सेवे सकलविपदां शाङ्करं तत्कळत्रम् खण्डीकृत्य प्रकृतिकुटिलं कल्मषं प्रातिभश्री शुण्डीरत्वं निजपदजुषां शून्यतन्त्रं दिशन्ति तुण्डीराख्ये महति विषये स्वर्णवृष्टिप्रदात्री चण्डी देवी कलयति रतिं चन्द्रचूडालचूडे येन ख्यातः भवति स गृही पूरुषो मेरुदन्वा यद् दृक्कोणे मदननिगमप्राभवं भोभवीति यत्प्रीत्या एव त्रिजगदधिपः जृम्भते किं पचानः कम्पातीरे स जयति महान् कश्चिद् ओजः विशेषः धन्या धन्या गतिरिह गिरां देवि कामाक्षि कामं निन्द्यां विन्द्या सपदि जडतां कल्मषाद् उन्मिषन्ति साध्वी माध्वीरस मधुरता भञ्जनी मञ्जुरीतिः वाणी वेणी जडिति वृणुतात् स्वर्धुनी स्पर्धिनी माम् यस्या वाटी हृदयकमलं कौसुमी योगभाजां यस्या पीठी सततशिशिराशीकरै माकरन्दैः यस्या पेटी श्रुतिपरिचलन् मौलिरत्नस्य काञ्ची सा मे सोम आभरणमहिषी साधयेत् काङ्क्षितानि
एका माता सकलजगतां गीयुषी ध्यानमुद्रा एकाम्र अधीश्वरचरणयोः एकतानां समिन्दे ताटङ्ग उद्यन्मणिगणरुचा ताम्रकर्णप्रदेशाः तारुण्यश्रीस्तबकिततनुः तापसी कापिबाला दन्तादन्तिप्रकटनकरी दन्तिभिः मन्दयानैः मन्दाराणामदपरिणतिं मथ्नति मन्दहासैः अङ्कुराभ्यां मनसि जतरोः अङ्कित उराः कुचाभ्याम् अन्तःकाञ्ची स्फुरति जगताम् आदिमा कापि माता त्रयम्बककुटुम्बिनीं त्रिपुरसुन्दरीम् इन्दिरां पुलिन्दपतिसुन्दरीं त्रिपुरभैरवीं भारतीं मतङ्गकुलनायिकां महिषमर्दिनीं मातृकां भणन्ति विविधोत्तमा विकृतिमेव कामाक्षिते महामुनिमनोनटी महितरम्यकम्पातटी कुटीरकविकारिणी कुटिलबोधसंहारिणी सदा भवतु कामिनी सकलदेहिनां स्वामिनी कृपातिशयकिङ्करी मम विभूतये शाङ्करी जडा प्रकृतिनिर्धना जनविलोचन अरुन्तदा तुदाः नराजननिवीक्षणं क्षणमवाप्य कामाक्षिते वचस्सु मधुमाधुरीं प्रकटयन्ति पौरन्दरी विभूतिशिदुविडम्बना वपुषि मान्मतीं प्रक्रियां घनस्तनतटस्फुटस्फुरितकञ्चुली चञ्चुली कृतत्रिपुरशासना सुजनशीलता उपासना दृशोः सरणिम् अश्नुते मम कदा नु काञ्चीपुरे परापरमयोगिनां हृदयचित्कला पुष्कला कवीन्द्रहृदये चरी परिगृहीत काञ्चीपुरी निरूढकरुणाजरी निखिललोकरक्षाकरी मनःपथदवीयसी मदनशासनप्रेयसी महागुणगरीयसी मम दृशो अस्तु नेदीयसी धनेन न रमामहे कलजनान्न सेवामहे न चापलम् अयामहे भवभयात् न दूयामहे स्थिरां तनुमहे तरां मनसि किञ्च काञ्चीरथ स्मरान्तः कुटुम्बिनी चरणपल्लव उपासनां सुरापरिजना वपुर्मनसि जाय वैरायते त्रिविष्टपनितम्बिनी कुचतटी च केली गिरिः गिरस्सुरभयो वयस्तरुणिमा दरिद्रस्य वा कटाक्षसरणौ क्षणं निपतितस्य कामाचिते पवित्रय जगत्त्रयी विबुध बोधजीवातुभिः पुरत्रयविमर्दिनः पुलककञ्चुलीदायिभिः भवक्षयविचक्षणैः व्यसनमोक्षणैर्वीक्षणैः निरक्षरशिरोमणिं करुणया एव कामाक्षि मां कदा कलितकेलना कथमिव अम्ब काञ्चीपुरे कलायमुकुलत्विषः शुभकदम्ब दूर्वाङ्कुराः पयोदरबर आलसा कविजनेषु ते बन्धुराः पचेलिमकृपारसा मम पतन्ति मार्गे दृशः अशोद्यम् अचल उद्भवं हृदयनन्दनं देहिनाम् अनर्घम् अधिकाञ्चि तत्किमपि रत्नम् उद्योतते अनेन समलङ्कृता जयति शङ्कर अङ्कस्थली कदा अस्य मम मानसं व्रजति पेटिका विभ्रमम् परा अमृतजरी प्लुता जयति नित्यम् अन्तश्चरी नृणामपि बहिश्चरी परमसंवेदिकात्मिका महद्भिः अपरोक्षिता सततमेव काञ्चीपुरे मम अन्वहम् अहं मतिः मनसि कापि माहेश्वरी तमो विपिनदा विनं सततमेव काञ्चीपुरी विकाररसिका परा परमसंविद् वीरुहे उर्वीरुहे कटाक्षनिगलैर्दृढं हृदयदुष्टदन्तावलं चिरं नयतु मामकं त्रिपुरवैरसीमन्तिनी त्वमेव सति चण्डिका त्वमतते विचामुण्डिका त्वमेव परमातृका त्वमसि योगिनी रूपिणी त्वमेव किल शाम्भवी त्वमिह कामकोटिजया
त्वमेव विजया त्वयि त्रिजगदम्ब किं ब्रूमहे परे जननि पार्वती प्रणतपालिनी प्रातिभ प्रदात्रि परमेश्वरी त्रिजगदाश्रिते शाश्वते त्र्यम्बककुटुम्बिनी त्रिपदसङ्गिनी त्रिक्षणे त्रिशक्तिमयि वीक्षणं मयि निदेहि कामाक्षिते मनो मधुकरोत्सवं विदति मनीषाजुषं स्वयं प्रभव वैकरी विपिनवीतिका आलम्बिनी अहो शिशिरिता कृपा मधुरसेन कम्पातटे चराचरविदायिनी चलति कापि चित्मञ्जरी कलावती कलाभृतः मुकुटसीम्नि लीलावती पृहावती महेश्वरे भुवनमोहने भास्वती प्रभावती रमे सदा महितरूपशोभावती त्वरावती परे सदां गुरुकृपा अम्बुधारावती त्वयैव जगदम्बया भुवनमण्डलं सूयते त्वयैव करुणार्द्रया तदअथ रक्षणं नीयते त्वयैव करकोपया नयनपावके हूयते त्वयैव सति कामया जगति सन्ततं स्थीयते चराचर जगन्मयीं सकलहृन्मयीं चिन्मयीं गुणत्रयमयीं जगत्त्रयमयीं त्रिधामामयीं पर अपरमयीं सदा दश दिशां निशा अर्हमयीं परां सततसन्मयीं मनसि कामकोटिं भजे जय जगदम्बिके हरकुटुम्बिनी वक्त्ररुचा चितशरदम्बभुजे गणविडम्बिनी केशरुचा परम अवलम्बनं भव सम आदृतकाञ्चीपुरे मम गद संविदः जडिमडम्बर ताण्डविनः भुवनजननी भूषा अभूतचन्द्रे नमस्ते कलुषशमनी कम्पातीरगेहे नमस्ते निखिलनिगमवेद्ये नित्यरूपे नमस्ते परशिवमयी पाशच्छेदहस्ते नमस्ते क्वणत्काञ्ची काञ्चीपुरमणि विपञ्ची लयजरी शिरकम्पा कम्पा वसतिः अनुकम्पा जलनिधिः घनश्यामा श्यामा कठिनकुचसीमा मनसि मे मृगाची कामाची हरनटन साक्षी विहरतात् समरविजयकोटि साधक आनन्दधाटी मृदुगुणगणपेटी मुख्यकादम्ब भावाटी मुनिनुत परिपाटी मोहित अज अंडकोटी परमशिववधूटी पातु मां कामकोटी इमं परवरप्रदं प्राकृतिपेशलं पावनं परा अपराचिदाकृति प्रकटनप्रदीपायितं स्तवं पठति नित्यदा मनसि भावयन् अम्बिकां जपैरलं मकैः अधिकदेहसंशोषणैः स्तुतिशतकं सम्पूर्णम्।